अथैकोनत्रिंशः सर्गः। तथागताम् ताम् व्यथितामनिन्दिताम् व्यपेतहर्षाम् परिदीनमानसाम् शुभाम् निमित्तानि शुभानि भेजिरे नरम् श्रिया जुष्टमिवोपजीविनः। तस्याः शुभम् वाममरालपक्ष्मराजीवृतम् कृष्णविशालशुक्लम् प्रास्पन्दतैकम् नयनम् सुकेश्यामीनाहतम् पद्ममिवाभिताम्रम् भुजश्च चार्वञ्चितपीनवृत्तः परार्ध्यकाला गुरुचन्दनार्हः अनुत्तमेनाध्युषितः प्रियेण चिरेण वामः समवेपताशु गजेन्द्रहस्तप्रतिमश्च पीनस्तयोर्द्वयोः संहतयोस्तु जातः प्रस्पन्दमानः पुनरूरुरस्या रामम् पुरस्तात् स्थितमाचचक्षे शुभम् पुनर्हेम समानवर्णमीषद्रजोध्वस्तमिवामलाक्ष्याः वासस्थितायाः शिखराग्रदन्त्याः किञ्चित् परिस्रंसत चारुगात्र्याः एतैर्निमित्तैरपरैश्च शुभ्रूः सञ्चोदिता प्रागपि साधुसिद्धैः वातातपक्लान्तमिव प्रणष्टम् वर्षेण बीजम् प्रति सञ्जहर्ष तस्याः पुनर्बिम्बफलाधरोष्ठम् स्वक्षिभ्रुकेशान्तमरालपक्ष्मा वक्त्रम् बभासे स्मितशुक्लदंष्ट्रम् राहोर्मुखाच्चन्द्र इव प्रमुक्तः सावीतशोकाव्यपनीततन्द्रीशान्तज्वरा हर्षविवृद्धसत्त्वा अशोभतार्या वदनेन शुक्ले शीतांशुना रात्रिरिवोदितेन। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 29 सर्गः।